ओम नमः शिवाय। प्रिय भक्तों, हिंदू धर्म में भगवान शिव की सबसे अधिक पूजा की जाती है, क्योंकि माना जाता है कि भगवान शिव भोलेनाथ थोड़ी सी पूजा से ही प्रसन्न हो जाते हैं। तो भक्तों, अगर तुम धन की कमी से परेशान हो और नौकरी या व्यवसाय में कठिनाई चल रही है, तो भगवान भोलेनाथ की कृपा से हम आपको आज एक बहुत ही चमत्कारी मंत्र बताने जा रहे हैं, जिसके नियमित 108 बार जाप या श्रवण से आपकी सभी परेशानियां दूर हो जाएगी और आपका घर धन धान्य से भरपूर हो जाएगा। भगवान शिव, जिन्हें महादेव कहा जाता है, अज्ञानता के अंधकार को मिटाने वाले हैं। उनका नाम लेने मात्र से भक्तों के सभी पाप दूर हो जाते हैं और उन्हें मोक्ष की प्राप्ति होती है। भगवान शिव की कृपा से भक्तों के जीवन में सुख समृद्धि आती है। भगवान शिव का आशीर्वाद उन्हीं को प्राप्त होता है जो श्रद्धा और भक्ति से उनका ध्यान करते हैं। उनके नाम का जाप या श्रवण करने से सभी कठिनाइयाँ सरल हो जाती है। तो भक्तों, आइए धन धान्य से भरपूर करने वाले, सभी कष्टों का नाश करने वाले देवों के देव महादेव का यह चमत्कारी बीज मंत्र पूरा 108 बार सुन लेते हैं। इससे पहले आपसे विनम्र निवेदन है कि अगर आपको हमारा वीडियो पसंद आया हो तो एक लाइक ज़रूर करें और हमारे YouTube चैनल मंत्र संहिता को सब्सक्राइब करें। कमेंट में हर हर महादेव लिखकर अपनी उपस्थिति दे। मंत्र इस प्रकार है। ओम नमः शंभवाय च मयोभवाय च नमः, शंकराय च मयस्कराय च नमः, शिवाय च शिवतराय च। ओम नमः शंभवाय च मयोभवाय च नमः, शंकराय च मयस्कराय च नमः, शिवाय च शिवतराय च। ओम नमः शंभवाय च मयोभवाय च नमः, शंकराय च मयस्कराय च नमः, शिवाय च शिवतराय च। ओम नमः शंभवाय च मयोभवाय च नमः, शंकराय च मयस्कराय च नमः, शिवाय च शिवतराय च। ओम नमः शंभवाय च मयोभवाय च नमः, शंकराय च मयस्कराय च नमः, शिवाय च शिवतराय च। ओम नमः शंभवाय च मयोभवाय च नमः, शंकराय च मयस्कराय च नमः, शिवाय च शिवतराय च। ओम नमः शंभवाय च मयोभवाय च नमः, शंकराय च मयस्कराय च नमः, शिवाय च शिवतराय च। ओम नमः शंभवाय च मयोभवाय च नमः, शंकराय च मयस्कराय च नमः, शिवाय च शिवतराय च। ओम नमः शंभवाय च मयोभवाय च नमः, शंकराय च मयस्कराय च नमः, शिवाय च शिवतराय च। ओम नमः शंभवाय च
मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः।
शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः
शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च
मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ
शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च
मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ
नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च